अथ विश्वविजयसरस्वती कवचम्। ध्यानम्। सरस्वतीं शुक्लवर्णां सस्मितां सुमनोहरां कोटिचन्द्रप्रभाजुष्ट पुष्टश्रीयुक्तविग्रहाम् वह्निशुद्धांशुकाधानां सस्मितां सुमनोहरां रत्नसारेन्द्रखचित वरभूषणभूषितां सुपूजितां सुरगणैः ब्रह्मविष्णुशिवादिभिः वन्दे भक्त्या वन्दितातां मुनीन्द्रमनुमानवैः। अथ मन्त्रः। ॐ श्रीं ह्रीं सरस्वत्यै स्वाहा। अथ कवचम्। ब्रह्मोवाच। शृणु वत्स प्रवक्ष्यामि कवचं सर्वकामदम् श्रुतिसारं श्रुतिसुखं श्रुत्युक्तं श्रुतिपूजितम् उक्तं कृष्णेन गोलोके मह्यं वृन्दावने वने रासेश्वरेण विभुना रासे वै रासमण्डले अतीव गोपनीयं च कल्पवृक्षसमं परम् अश्रुताद्भुतमन्त्राणां समूहैश्च समन्वितम् यद्धृत्वा भगवान् शुक्रः सर्वदैत्येषु पूजितः यद्धृत्वा पठनाद् ब्रह्मन् बुद्धिमांश्च बृहस्पतिः पठनाद्धारणाद्वाग्मी कवीन्द्रो वाल्मीको मुनिः स्वायम्भुवो मनुश्चैव यद्धृत्वा सर्वपूजितः। कणादो गौतमः कण्वः पाणिनिः शाकटायनः ग्रन्थं चकार यद्धृत्वा दक्षः कात्यायनः स्वयं धृत्वा वेदविभागं च पुराणान्यखिलानि च चकार लीलामात्रेण कृष्णद्वैपायनः स्वयं शातातपश्च संवर्तो वसिष्ठश्च पराशरः यद्धृत्वा पठनाद्ग्रन्थं याज्ञवल्क्यश्चकारसः ऋष्यशृङ्गो भरद्वाजः आस्तिको देवलस्तथा जैगीषव्योऽथ जाबालिः यद्धृत्वा सर्वपूजिताः। कवचस्यास्य विप्रेन्द्र ऋषिरेष प्रजापतिः स्वयं बृहती छन्दो देवता शारदाम्बिका सर्वतत्त्वपरिज्ञाने सर्वार्थसाधनेषु च कवितासु च सर्वासु विनियोगः प्रकीर्तितः। श्रीं ह्रीं सरस्वत्यै स्वाहा शिरो मे पातु सर्वतः। श्रीं वाग्देवतायै स्वाहा भारं मे सर्वदावतु। ॐ सरस्वत्यै स्वाहेति श्रोत्रे पातु निरन्तरम्। ॐ श्रीं ह्रीं भारत्यै स्वाहा नेत्रयुग्मं सदावतु। ऐं ह्रीं वाग्वादिन्यै स्वाहा। नासां मे सर्वतोऽवतु। ॐ ह्रीं विद्याधिष्ठात्रिदेव्यै स्वाहा ओष्ठं सदावतु। ॐ श्रीं ह्रीं ब्राह्म्यै स्वाहेति दन्तपङ्क्तिः सदावतु। ऐमित्येकाक्षरो मन्त्रो मम कण्ठं सदावतु। ॐ श्रीं ह्रीं पातु मे ग्रीवां स्कन्धौ मे श्रीं सदावतु। ॐ श्रीं विद्याधिष्ठात्रिदेव्यै स्वाहा वक्षः सदावतु। ॐ ह्रीं विद्यास्वरूपायै स्वाहा मे पातु नाभिकाम्। ॐ ह्रीं ह्रीं वाण्यै स्वाहेति मम हस्तौ सदावतु। ॐ सर्ववर्णात्मिकायै पादयुग्मं सदावतु। ॐ वागधिष्ठात्रिदेव्यै स्वाहा सर्वं सदावतु। ॐ सर्वकण्ठवासिन्यै स्वाहा प्राच्यां सदावतु। ॐ ह्रीं जिह्वाग्रवासिन्यै स्वाहाग्निदिशि रक्षतु। ॐ ऐं ह्रीं श्रीं क्लीं सरस्वत्यै बुधजनन्यै स्वाहा। सततं मन्त्रराजोऽयं दक्षिणे मां सदावतु। ॐ ह्रीं श्रीं त्र्यक्षरो मन्त्रो नैऋत्यां मे सदावतु। कविजिह्वाग्रवासिन्यै स्वाहा मां वारुणेवतु। ॐ सर्वाम्बिकायै स्वाहा वायव्ये मां सदावतु। ॐ ऐं श्रीं गद्यपद्यवासिन्यै स्वाहा मामुत्तरेवतु। ॐ सर्वशास्त्रवासिन्यै स्वाहैशान्यां सदावतु। ॐ ह्रीं सर्वपूजितायै स्वाहा चोर्ध्वं सदावतु। ॐ ऐं ह्रीं पुस्तकवासिन्यै स्वाहाधो मां सदावतु। ॐ ग्रन्थबीजरूपायै स्वाहा मां सर्वतोऽवतु। इति ते कथितं विप्र ब्रह्ममन्त्रौघविग्रहम् इदं विश्वजयं नाम कवचं ब्रह्मरूपकम्। पुराश्रुतं धर्मवक्त्रात् पर्वते गन्धमादने तव स्नेहान्मया ख्यातं प्रवक्तव्यं न कस्यचित्। गुरुमभ्यर्च्य विधिवत् वस्त्रालङ्कारचन्दनैः प्रणम्य दण्डवद्भूमौ कवचं धारयेत् सुधीः। पञ्चलक्षजपेनैव सिद्धं तु कवचं भवेत् यदि स्यात् सिद्धकवचो बृहस्पतिसमो भवेत्। महावाग्मी कवीन्द्रश्च त्रैलोक्यविजयी भवेत् शक्नोति सर्वं जेतुं स कवचस्य प्रसादतः। इदं ते काण्वशाखोक्तं कथितं कवचं मुने स्तोत्रं पूजाविधानं च ध्यानं वै वन्दनं तथा। इति श्रीब्रह्मवैवर्ते ध्यानमन्त्रसहितं विश्वविजयसरस्वती कवचं सम्पूर्णम्।